दिवस है आज का, धन्य घड़ी है आज। करें प्रभो प्रक्षाल हम भाव विशुद्धि काज। परम पावन अहो जिनवर, जगत की कलुषता हरते। स्वयं रागादि मल हरने, प्रभो प्रक्षाल हम करते। स्वयं की साधना करके त्रिजग की पूज्यता पाई। पूज्यता स्वयं की लख कर, प्रभो पूजा सहज करते। निहारे शांत मुद्रा। ॐ नमः सिद्धेभ्यः। ॐ मंगलं साहू मंगलं केवली पंडितोधमो मंगलं चत्तारि लोकोत्तमानंता लोकोत्तमा सिद्धा लोकोत्तमः साहू लोकोत्तमा केवली पंडितो धम्मो लोकोत्तमो चत्तारि शरणं प्रभवजामि अरिहन्ते शरणं प्रभवजामि सिद्धे शरणं प्रभवजामि साहू शरणं प्रभवजामि केवली पंडितं धम्मं शरणं प्रभवजामि। ॐ ह्रीं नमः। सर्वशान्तिं तुष्टिं पुष्टिं च कुरु कुरु स्वाहा। ॐ नमो अर्घते भगवते प्रक्षीणाशीष कल्मषाय दिव्य तेजो मूर्ति नमः। श्री शांतिनाथाय शांति कराय सब विघ्न प्रणाशनाय सब रोगापमृत्यु विनाशनाय सर्व परशत्रुपद्रव विनाशनाय सर्व क्षामरणावर विनाशनाय। ॐ राम ह्रीं ह्रूं ब्रह्म ह्रा अस्या उषा नमः। सर्वशान्तिं तुष्टिं पुष्टिं च कुरु कुरु स्वाहा। ॐ रोम छूं फट कीटम कीटम गाते गाते पर विज्ञान स्फुटे स्फुटे सहसखंडान कुरु कुरु परमंत्राण छिंदि परमंत्राण बिंदि बिंदि छा छा ह्रूं फट सर्वशान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं श्रीं क्लीं मीं अस्या उषा अनाहत विद्याय नमो अरिहं ताणमिरौ सर्वशान्तिं कुरु कुरु स्वाहा। ॐ आ ह्रां सी ह्रीं आ ह्रूं ऊ ह्रौ साहिरा जगतपद विनाशनाय ह्रीं शान्तिनाथाय नमः। सर्वशान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं श्री शान्तिनाथाय अशोकतरो सत्पतिहार मंडताय अशोकतरो सत्पतिहार शोभन प्रभुदाय हमलों भी जाय सर्वोपद शांति कराय नमः। सर्वशान्तिं कुरु कुरु स्वाहा। ॐ मे श्री शांतिनाथाय सुरपुष्पष्टि शतपतिहार मंडताय सुरपुष्पष्टि शतपतिहार शोभन परपदाय भमलों भी जाय सर्वोपद शांति कराय नमः। सर्वशान्तिं कुरु कुरु। ॐ मे श्री शांतिनाथाय दिव्य शतपतिहार मंडताय दिव्य शतपतिहार शोभन प्रदाय ममलों भी जाय सर्वोपद्रव शांति कराय नमः। सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्री शांतिनाथाय चामरोज्ज्वल सत्पतिहार मंडताय चामरोज्ज्वल सत्पतिहार शोभन प्रदाय रमलों भी जाय सर्वोपद्रव शांति कराय नमः। सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्री शांतिनाथाय सिंहासन सत्पतिहार मंडताय सिंहासन सत्पतिहार शोभन प्रदाय गमलों भी जाए सर्वोपद्रव शांति कराय नमः। सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्री शांतिनाथाय भामंडल सत्पतिहार मंडताय भामंडल सत्पतिहार शोभन प्रदाय झमलों भी जाए सर्वोपद्रव शांति कराय नमः। सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्री शांतिनाथाय दुंदुभी शतपतिहार मंडताय दुंदुभी शतपतिहार शोभन प्रदाय समलूं भी जाय सर्वोपद्रव शांति कराय नमः। सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्री शांतिनाथाय छत्रेते शतपतिहार मंडताय छत्रेते शतपतिहार शोभन प्रदाय खमलों भी जाय सर्वोपद्रव शांति कराय नमः। सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्री शांतिनाथाय प्रतिहार अष्टशत बीजा अष्ट मंडन मंडताय सर्वविघ्न शांति कराय नमः। सर्वशान्तिं कुरु कुरु। तव भक्ति प्रसादाता लक्ष्मीपुर राजगृह पदभ्रष्टोपद्रव दारिद्र्यभोपद्रव स्वेच्चक्र परचक्रभोपद्रव प्रचंड पवनद्रवद्रव डाकनी शाकनी भूत पिशाच के तोपद्रव दुर्भिक्ष व्यापार वृद्धि रेतो उपद्रवणानां विनाशन भवतो। शांतिरस्तो शिवमस्तो जयरस्तो नित्यमारग्रस्तो सर्वसाम पुष्टुरस्तो तुष्टुरस्तो समृद्धरस्तो कल्याणमस्तो सुखमस्तो आपदरस्तो गोलगोधंधास्तो श्री सद्धर्म बला आयु आरोग्य अभिवृद्धिरस्तो। ओम ह्रीं अरम नमो संपूर्ण कल्याण मंगल रूप मोक्ष पुरुषारस भवतु। ओम नमो वृषभाय मृत्युंजय सर्वजीव शरणाय परम ब्राह्मणे अष्ट प्रतिहार सहता नाम भूत यक्ष वसम कराय परम पूज्य आचार्य श्री 108 सौभाग्य सागर जी मुनिंद्र चतुर्विध संघस्य सांधारा कर्ता परवानस्य उपस्थित सर्व श्रावक श्रावक सकल समाजस्य सर्वं कुरु कुरु। ओम नमोदय मृत्यु स्थान शुभं कराय अग्र रूपेण ओम ठ ठ ठ स्वाहा। ओम नमो अर्हते भगवते ओम नमो अर्हते भगवते देवादिदेव सर्वोपद्रव विनाशनाय सर्वा मृत्युंजय करणाय सर्वसिद्धिकराय ह्रीं ह्रीं श्रीं श्रीं ओम ओम ठा ठा झं वं छा पहा अह छीं हंसा अश्या उषा अर्हं परम पूज्य आचार्य श्री 108 सौभाग्य सागर जी मुनिंद्र चतुर्विध संघस्य उपस्थित सर्व श्रावक श्रावकस्य सकल समाजस्य घाते घाते आयुष्यं वर्धे वर्धे स्वाहा। ओम ह्रां नमो अरिहं ताणं ओम ह्रीं नमो सिद्धाणं ओम ह्रूं नमो आयनियाणं ओम ह्रौं नमो वज्रायणं ओम ह्रां नमो लोहि सव्वसावणं परम पूज्य आचार्य श्री 108 सौभाग्य सागर जी मुनिंद्र चतुर्विध संघस्य उपश्रावकस्य सकल समाजस्य सर्वग्रहारिष्टाय नमः नमः अपमृत्युं घाते घाते सर्वशान्तिं कुरु कुरु। ओम ह्रीं श्रीं क्लीं ऐं श्री विश्वनाथतीर्थंकराय नमः। ओम ह्रीं श्रीं भद्वद्वागवादिनी सरस्वती ह्रीं नमः। ओम नमो वैवदो वट्टमानसर्यस्सं चक्रं ज्वलन्तं गच्छै आयसं पायणां लूयाणां भूयाणां जदेवा विवादेडवा थम्बेडवा रंगेडवा रांगेडवा मोयणवा सर्वजीव सत्ताणां अपराधुभवतु रक्ष रक्ष स्वाहा। ओम ह्रीं रं झं वं वः पा अह परम पूज्य आचार्य श्री 108 सौभाग्य सागर जी मुनिंद्र सर्वामृत्युंजय कुरु कुरु स्वाहा। ओम ह्रीं रं झं वं वः पा अह चतुर्विध संघस्य सर्वामृत्युंजय कुरु कुरु स्वाहा। ओम ह्रीं रं झं वं वः पा अह सांधरा कर्ता परवरस मनीष जैन मीनू जैन अक्षदन वंशिका जैन सुरेंद्र जैन शुभम जैन सर्वामृत्युंजय कुरु कुरु स्वाहा। ओम ह्रीं रं झं वं वः पा अह सचिन जैन प्रेरणा जैन रिद्धि जैन सिद्धि जैन तरसचंद जैन वैभव जैन अनिल कुमार जैन आर्जव जैन सर्वामृत्युंजय कुरु कुरु स्वाहा। ओम ह्रीं रं झं वं वः पा अह राकेश जैन मुकेश जैन आयुष जैन सुकुमाल जैन चमनलाल जैन विवेक जैन उत्कर्ष जैन अरविंद जैन संयम जैन अरहंत जैन राजेश जैन बबता जैन सर्वामृत्युंजय कुरु स्वाहा। ओम ह्रीं रं झं वं वः पा अह रविंद्र जैन रोहित लिखा है, क्या लिखा है? रोहित जैन प्रभाव जैन सुशील जैन नवनीत जैन सर्वामृत्युंजय कुरु कुरु स्वाहा। ओम ह्रीं रं झं वं वः पा अह विनोद जैन सर्वामृत्युंजय कुरु कुरु स्वाहा। ओम ह्रीं रं झं वं वः पा अह संघसारथी नेमचंद जैन उषा जैन अंकुर जैन अमित जैन सचिन राधेपुरी बालिश जैन ईशा जैन जरीश चंद जैन सुनीता जैन श्रेयांश जैन हरिद्वार दयाचंद जैन दीपक जैन नेहा जैन निष्ठा जैन दृष्टि काकू जैन सूर्यनगर, प्रवीण जैन, रूबी जैन, सम्यक जैन, संभव जैन, मनीष जैन, शिखा जैन, श्रांश जैन, भव्य जैन, शीर्षागंज, पवन जैन, अंजू जैन, सर्वाप मृत्युंजय कुरु कुरु स्वाहा। ओम ह्रीं मरं सं वं वा पा अह उपस्थित सर्व श्रावक श्रावकस्य सकल समाजस्य सर्वाप मृत्युंजय कुरु कुरु स्वाहा। ओम ह्रीं मरं जं वं वः पा अह स्वास्थ्य हेतु उग्रसेन जैन, राजेश क्या नाम है सुहाने का, राजेश जैन सुहाने सर्वा मृत्युंजय को स्वाहा। ओम ह्रीं मरं जगत शांति करे श्री शांतिनाथाय नमः सर्वोपद्रव शांतिम कुरु कुरु। ओम ह्रीं मरं जगत शांति करे श्री शांतिनाथाय नमः सर्वोपद्रव शांतिम कुरु। ओम ह्रीं मरं जगत शांति करे श्री शांतिनाथाय नमः सर्वोपद्रव शांतिम कुरु कुरु स्वाहा। संपूजिकानां यतीन सामान्य तपोधनानां देष्टराष्ट्रस्य पुरगस्य राज्यः करोतु शांति भगवान् जिनेन्द्रः करोतु शांति भगवान् जिनेन्द्रः करोतु शांति भगवान् जिनेन्द्रः। शांतना श्री शांतना जिनेन्द्राय नमः। अड़कपद प्राप्ताय अर्घम निर्वापामति स्वाहा। श्री मनुष्य व्रतनाथ जिनेन्द्राय नमः। अड़कपद प्राप्ताय अर्घम निर्वापामति स्वाहा। शासनाय श्री वर्धमान जिनेन्द्राय नमः। अणकपद प्राप्ताय अर्घम निर्वापामति स्वाहा। द्वितीयायाम गर्भमंगल मंडिताय श्री पार्श्वनाथ जिनेन्द्राय नमः। अणकपद प्राप्ताय अर्घम निर्वापामति स्वाहा। प्रेम श्री विश्वादि महावीर पर्यंत चतुर्वृत्त तंकरभ्यो नमः। अणकपद प्राप्ताय अर्घम निर्वापामति स्वाहा। सिद्ध परम जिन सरस्वती देवी नमः। अणकपद प्राप्ताय अर्घम निर्वापामति स्वाहा। अंदुल पुष्प चरुले दीप धूप शुभावनी फल अर्घमयस्यत में करो नित्य सर्व पाप विनाश भी अब जन्म मृत्यु रोग मेरा हे प्रभु तुम नाश दो। विनती यही है ये को मेरी शिवपुरी में वास हो। वर्णाक्षर को पूजता मन वच काय लगा योगी ध्यान लगावता तो रब मंगवाए। ओम आम क्रोम ह्रीं सर्वा मृत्युंजय करें सर्व शांति रक्षा मृत्युंजय अर्घम पामती स्वाहा। चार शिरोमणि आदि सागर जी महाराज जिनके पट्टाधीश काय महावीर कीर्ति मुनिराज जिनके पद पर शोभित होती शूरी सन्मत सिंधु महान। अर्घ चढ़ा कर करो प्रार्थना पाने को शिवपुर का धाम। ओम रो परम पूज्य आचार्य श्री 112 आदि सागर महावीर कीर्ति विमल सागर सन्मति सागर गुरुभ्यो नमः। अड़कपद प्राप्ताय अर्घम द्रव पामते स्वाहा। सौभावों का निर्मल जल है विनय भाव का है चंदन गुरु बंदन ही अक्षत है ये। तन से आत्मसमर्पण मोह छो विकास मन करो परम पूज्य शिरोमणि सौभाग्य सिंधु जी को नमन करो। ओम प्रोम परम पूज्य परंपराचार्य श्री 108 सौभाग्य सागर जी गुरुभ्यो नमः। अणकपद प्राप्ताय अर्घम द्रवपामते स्वाहा। सौभाग्य गुरु के प्यारे शिष्य हम इनकी पूजा रचाते हैं। गुरुवर श्री सुरत्न सुर परम पूज्य स्थविर संत शिक्षा सुरत्न सागर गुरुभ्यो नमः। अनर्घपद प्राप्ति अर्घ्यम निर्पामिति स्वाहा। नमो सूर्य।